नमः अस्तु संस्कृतायै। मस्तु। अद्य सर्वेषां स्वागतम् अस्मिन् कार्यक्रमे। सरलसंस्कृतसम्भाषण उक्षणयोजनायाः अन्तर्गते प्रेरणासत्रमिदम् आयोजितम्। अत्र आगतानां सर्वेषाम् अहं हार्दम् अभिनन्दनं स्वागतं च विवरामि। यथा संस्थाने निर्दिष्टाः सर्वविधकार्यक्रमाः समयेन भवन्तु इति अनेन क्रमेणैव कार्यक्रमस्य यदा आरम्भः भवति अस्माकं संस्कृतौ, तदा सरस्वतीवन्दना वैदिकमङ्गलाचरणं च भवति एव। तेन व्याजेनैव अद्य अस्मिन् कार्यक्रमे अहम् अत्र उपस्थिता ऋचा महोदयाम् आह्वयामि, निवेदयामि च सरस्वतीवन्दनां कृत्वा कार्यक्रमम् इदम् अग्रे सारयतु। ऋचा भगिनी। नमो नमः महोदय। नमः संस्कृताय। सरस्वती वंदना। वीणानिनादिनी वन्दनम् कुर्मो ते वन्दनम्। वीणानिनादिनी वन्दनम् कुर्मोऽयं ते वन्दनम्। हे पापपुञ्जविनाशिनि, हे भव्यभावप्रकाशिनि, कुरु सत्यशिवसुन्दरि जगदम्बिके वरदायिनी, सद्बुद्धिदायिनी वन्दनम् कुर्मो वयं ते वन्दनम्। ते वन्दनं ते वन्दनम् कुर्मो वयं ते वन्दनम्। ऐराष्ट्रशक्ति प्रफुल्लिते, अय्यार्यभक्ति देवते, स्वर्णादमविरलमञ्जुभान् देवी पूरय भारते, विद्याविभाविनी वन्दनम् कुर्मो वयं ते वन्दनम्। ते वन्दनं ते वन्दनं कुर्मो वयं ते वन्दनम्। हे देवी वीणावादिनी, माता सरस्वती ज्ञान दे, जड़ चेतना प्रतिबोधिनी, वीणा निनादय भारते, चेतो विकाशिनी वन्दनम् कुर्मो वयं ते वन्दनम्। वीणानिनादिनी वन्दनम् कुर्मो वयं ते वन्दनम्। ते वन्दनं ते वन्दनं कुर्मो वयं ते वन्दनम्।
धन्यवाद। अतीव शोभनम् अति उत्तमं यथा नाम तथैव ध्वनि धन्यवाद। अनेन क्रमेणैव बहुशः धन्यवादः भगिनी अनेन क्रमेणैव उत्तरप्रदेशसंस्कृतसंस्थानस्य तत्र संस्थानगीतिका अपि अस्मिन् कार्यक्रमे भवेत् तन्निमित्तमहं गीता भगिनी महोदयां निवेदयामि गीता भगिनी अत्र आगत्य संस्थानगीतिकां तत्र कुर्यात् इति गीता भगिनी सर्वेभ्यो नमो नमः सुप्रभातम् श्रुतिसारभारविचारहारं ग्राहयत् प्रतिपलमलं निजसंस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलम् ऋषिमुनिमहापुरुषादिभूषित संस्कृतं जन्याच्छ्रुतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् वसुधादिकविकमनीयरचना सारकं गुणिमन्दिरं भवभूतिपञ्चमवेदभारत भावभावनचन्दिरं कविकालिदासकलाकलापं दर्शयत् कविसंश्रितं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् प्राकर्तकवित्वविकासकं मृदुपालिकाव्यविभावकं पुरुषार्थपथसंसर्जकं प्रादेशिकं गुरुदर्शकं भाषाप्रसारणधर्मलीनं मौलिकं बुद्धभावितं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् योगप्रयोगपुरोहितादि सुराष्ट्रवैभवरक्षकं निद्रानिमीलितचक्षुषां दूतमेव नेत्रविमोचकम् साहित्यदर्शनमूलभित्ति नवीनकविगुणशोधकं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् धन्यवादः। धन्यवादः भगिनी शोभनम् अतीव उत्तमम् यथा कार्यक्रमः अग्रे गच्छेत् अस्मिन्नेव क्रमे अस्माकं समन्वयकाः अत्र उपस्थिताः सन्ति तेषु एव अस्माकं समन्वयकाः श्रीमन्तः दिव्यरञ्जनमहाभागाः अत्र उपस्थिताः अहं महोदयं निवेदयामि यत् संस्थानेन यथा यथा संस्कृतस्य कार्यक्रमाणि तत्र कृतानि पुनश्च क्रियन्ते अपि तस्य प्रास्ताविकम् अस्मन्मध्ये भवन्तः एकवारं वदन्तु अस्मान् अभिसिञ्चन्तु च वयमपि जानीमः संस्कृतस्य तत्र प्रदेशे कानि कानि कार्यक्रमाणि चलन्ति तत्रापि वयं संलग्नः भवामः संस्कृतस्य पुनरुत्थानं भवेत् नूतनोत्थानं भवेत् इति एव कामयामः। श्रीमन्तः दिव्यरञ्जनमहाभागाः। ओम पावकाना सरस्वती वाजेभिर्वाजरीवती यज्ञं वष्टो धिया वसुः
ओम शांति शांति शांति। अत्र उपस्थिताः अस्माकं अद्यतनसत्रस्य प्रेरकाः सम्माननीयाः डॉक्टर रामप्रवेश त्रिपाठीवर्याः, अथ च अस्माकम् उत्तरप्रदेशसंस्कृतसंस्थानस्य समेपि आदरणीयाः अधिकारिणः, समेपि समन्वयकाः, ये च नित्यनिरन्तरम् अहर्निशं संस्कृतसेवायै संरताः अस्माकं समेपि प्रशंसार्हाः प्रशिक्षकाः, अथ च सरस्वती साधनतत्पराः समेपि प्रेयांशः छात्राः विद्यार्थिनः वा। महत् एतत् सौभाग्यं यत् अद्य संस्कृतभाषाशिक्षणकक्षान्तर्गतम् अत्र प्रेरणासत्रं समायोज्यते। अत्र यत् सत्रम् आयोज्यते वा येऽपि कार्यक्रमाः भवन्ति, तन्निमित्तं संस्थानेन किमपि लक्ष्यं मनसि निधाय एव एतादृशाः कार्यक्रमाः क्रियन्ते। तदर्थम् उत्तरप्रदेशसंस्कृतसंस्थानस्य स्थापना 1976 तमे वर्षे जाता आसीत्। तदा प्रभृति एव, यथा भवन्तः जानन्ति, कि संस्कृतेन सुसम्पन्नं भारतं भारतम् उच्यते। संस्कृतेन विहीनः देशः केवलं इंडिया उच्यते। अतः अस्माकं भारतदेशं भारतम् अर्थात आभया प्रकाशया च प्रकाशेन च देदीप्यमानं कर्तुं संस्थानं 1976 तमात् वर्षात् एव आरभ्य कार्यं कुर्वन् अस्ति। भारतं भारतं कथं भवेत्, तत्र मुख्यं वर्तते संस्कृतम्। अतः अस्याः दैवीयगिरायाः विकासाय, प्रचाराय, प्रसाराय च सर्वदैव संस्थानं लक्ष्यं निधाय कार्यं कुर्वन् अस्ति। तदर्थं केचन कार्यक्रमाः, केचन योजनाः अत्र सञ्चाल्यन्ते। यथा एका योजना वर्तते, यस्याः योजनायाः भवन्तः स्वयं अङ्गभूताः ऑनलाइन माध्यमेन संस्कृतसम्भाषणकक्षा। अनया योजनया सहस्रशः छात्राः लाभान्विताः अभवन्। स्वसमयानुगुणं स्वसौविध्यानुगुणं स्वस्थाने एव स्थित्वा संस्कृतसम्भाषणं पठन्तः सन्ति छात्राः। तथैव संस्कृतसम्भाषणं ऑफलाइन माध्यमेन पठितुं साक्षात् शिक्षक गुरोः मुखात् पुरतः एव उपविश्य पठितुं संस्थानेन योजना सञ्चाल्यते, गृहे गृहे संस्कृतमिति। अत्र उत्तर प्रदेशे, सम्पूर्णस्मिन् प्रदेशे प्रायः सर्वेष्वपि जनपदेषु ऑफलाइन माध्यमेन संस्कृतसम्भाषणं पाठ्यते। पुनश्च अस्माकं संस्कृतभाषायां लिखिताः ग्रन्थाः अथ च भारतीयविद्याः सुरक्षिताः भवेयुः। एतदर्थं संस्थानेन अन्याः योजनाः सञ्चाल्यन्ते, यथा योगकक्षाः, पौरोहित्य, ज्योतिष, कर्मकाण्ड इत्यादि कक्षाः। अथ च यदि कश्चित् छात्रः संस्कृतविषयम् आधृत्य यूपीएससी परीक्षामपि लिखितुम् इच्छति, तदर्थमपि कक्षाः सञ्चाल्यन्ते। अत्र सर्वासामपि कक्षाणां मुख्यं वैशिष्ट्यम् एतद् यत्
कि सर्वापि कक्षाः संस्कृत विषये ये रुचिं स्थापयन्ति तेभ्यः अत्र निःशुल्कत्वेन सञ्चाल्यन्ते। एकमपि शुल्कं संस्थानं न स्वीकरोति। पुनश्च छात्राणाम् उत्साहवर्धनाय ये लघवः छात्राः सन्ति, विद्यालयेषु पठन्तः सन्ति, तेषां कृते वर्षे एकवारं मुख्यत्वेन प्रतियोगिताः आयोज्यन्ते। भवन्तः प्रायः सर्वेपि परिचिताः सन्ति कदाचित्, अहं मन्ये। पुनश्च आवर्षं सम्पूर्णे प्रदेशे बहूनि संस्कृतसम्मेलनानि अथ च बहवः संस्कृतगोष्ठयः, संस्कृतसम्बद्धाः कार्यक्रमाः, पत्रिकाणां, पुस्तकानां, लेखानां च प्रकाशनम्, अथ च अस्माकं ये विद्वांसः, गुरवः, पूजार्याः च सन्ति तेषां सम्माननम्, एतादृशान् बहून् कार्यक्रमान् संस्थानं करोति। तत्र निश्चयेन भवन्तः समेपि सहायकाः वर्तन्ते। भवतः विना एतादृशाः कार्यक्रमाः कदाचित् न भवितुम् एव अर्हन्ति। यदि छात्राः न भविष्यन्ति तर्हि कार्यक्रमाः कथं, योजनाः कथं न कदाचित् न भवितुम् अर्हन्ति। तत्र अहं मन्ये कि भवतां समेषामपि किमपि कर्तव्यम् अस्ति एव। संस्थानस्य यत् लक्ष्यमस्ति तत् लक्ष्यम् अग्रे सारयितुं वा लक्ष्यपूर्तये तत्र भवतां सर्वेषामपि कर्तव्यं वर्तते। यथा भवन्तः जानन्ति, अस्माकं शास्त्रेष्वपि आयाति कि दक्षिणां, गुरुदक्षिणां विना विद्या फलवती न भवति। तो अहं दक्षिणां तत्र इच्छामि। दक्षिणा का? अधुना भवन्तः वक्ष्यन्ते कि अधुनैव तो उक्तं संस्थानेन निःशुल्कं सर्वं करोति संस्थानं, पुनः दक्षिणा कथं? परं दक्षिणा तु देया एव अस्ति। दक्षिणां विना विद्या फलवती न भवति। तो गुरुदक्षिणा का? अहं मन्ये भवतां गुरवः मम वार्तया सह तत्र समर्थं प्रदास्यन्ति यत् दक्षिणा वयम् इच्छामः यत् केवलं यथा भवन्तः समेपि अत्र लाभान्विताः भवन्ति तथैव अपरान् आहूय अत्र संस्कृतसम्भाषणं पाठयन्तु, संस्कृतसम्भाषणं शिक्षयन्तु। बहवः तादृशाः अपि सन्ति ये संस्कृतसम्भाषणं पठितुम् इच्छन्ति, परं कदाचित् ते सम्यक् स्थानं न प्राप्नुवन्ति, कथं पठिष्यन्ति अवसरं न प्राप्नुवन्ति। ते कार्यरताः सन्ति, प्रातः गच्छन्ति, सायम् आगच्छन्ति गृहं, पुनः समयः नास्ति, कुत्र वा पठेयुः। तो भवतां मित्राणि सन्ति, तान् प्रेरयन्तु, तान् सूचयन्तु कि अनेन प्रकारेण भवन्तः समेपि संस्कृतसम्भाषणं पठितुं शक्नुवन्ति। तत्र लाभः तेषामपि अथ च भवतामपि। कथम् इत्युक्ते, कदाचित् अत्र भवन्तः संस्कृतसम्भाषणं पठितवन्तः, पुनः प्रश्नः उदेति यत् कि सम्भाषणं तत्र तु पठितवन्तः, परं यदा अभ्यासं न करिष्यामश्चेत् तत्र सम्भाषणं पुनः विस्मरिष्यामः। तो अभ्यासं कथं? पुनः जना वदन्ति, छात्राः वदन्ति कि अस्मान् परितः तु कश्चित् संस्कृतसम्भाषणकर्ता तु अस्ति एव न। तो स्वमित्राणि एव आहूय पाठनं कारयन्तु। यदा भवतः मित्राणि संस्कृतं ज्ञास्यन्ति तर्हि परस्परं वार्तालापं कर्तुं शक्नुवन्ति भवन्तः। अतः अहम् एतदेव निवेदयामि, किञ्चित् मम निवेदनमस्ति कि प्रत्येकं छात्रः न्यूनातिन्यूनं गुरुदक्षिणामाध्यमेन, गुरुदक्षिणाया कृते 5 मित्राणि, 5 बान्धवान् आहूय
तेषां पञ्जीकरणं कारयेत्। अथ च भवतां ये प्रशिक्षकाः सन्ति तेषां कार्यं ते भवन्तं पृच्छन्ति यत् पञ्च छात्राणां पञ्जीकरणं भवान् कारितवान्, भवती कारितवती। तत्र भवतां कर्तव्यस्य पालनं कुर्वन्तु, येन संस्थानस्य लक्ष्यम्, अस्माकं देशं कथं भारतं भविष्यति, तत्र भवतां समेषामपि सहयोगः अपेक्षितः। नाधिकं वच्मि, अस्माकम् अत्र प्रेरकाः सन्ति, तेषां मार्गदर्शनं, तेषां प्रेरणां वयं प्राप्स्यामः। पुनरेकवारं भवद्भ्यः सर्वेभ्यः शुभकामनाः प्रयच्छन् स्वां गिरां विरमामि। धन्यवादः। धन्यवादः महोदयः। भवतां मार्गदर्शनेन, भवतां तत्र आशीर्वचनेन वयम् एतद् मार्गदर्शनं प्राप्तवन्तः, ज्ञातवन्तः यत् अस्माभिः संस्कृताय किं कर्तव्यं, संस्कृतसंस्थानेन जनमानसाय किं किं क्रियते इति सर्वं वयं ज्ञातवन्तः। अहमपि निवेदयामि यत् भवन्तः अनेन मार्गेण चलित्वा एव संस्कृतस्य उत्थानाय अस्माभिः सह आगच्छन्तु, सहयोगं कुर्वन्तु च। अस्मिन्नेव क्रमे अस्माकं मध्ये तत्र अस्माकम् अग्रजा, अस्माकं भगिनी उपस्थिता, अस्माकं सहयोगिनी संस्कृतसंस्थानस्य प्रशिक्षिका डॉक्टर श्वेता बरनवाल भगिनी उपस्थिता अस्ति। यथा भवन्तः जानन्ति, कार्यक्रमे सर्वदा पुनश्च सर्वत्र जीवने अपि सदा अतिथि देवो भव इति सूक्तिः प्रचलति। तादृशानाम् अतिथीनां परिचयनिमित्तम् अहं तत्र आदरणीय डॉक्टर श्वेता बरनवाल भगिनी निवेदयामि। भगिनी महोदयस्य परिचयं भवत्याः मुखात् वयं श्रोतुमिच्छामः, ज्ञातुमिच्छामः। डॉक्टर श्वेता बरनवाल भगिनी। धन्यवादः। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। श्रीरामचन्द्रं शरणं प्रपद्ये। ॐ परमात्मने नमः। नमो नमः सर्वेभ्यः। उत्तर प्रदेश संस्कृत संस्थानस्य अस्मिन् प्रेरणासत्रे भवतां सर्वेषां हार्दं स्वागतम्, अभिनन्दनं च। कार्यक्रमे अस्मिन् मुख्य वक्तृत्वेन अतिथित्वेन च समागतानां डॉक्टर रामप्रवेश त्रिपाठी वर्याणां कार्यक्रमेऽस्मिन् हार्दं स्वागतम्, अभिनन्दनं च। इमे महोदयाः साम्प्रतं जनता इंटर कॉलेज पिपरा कछारदेवर्या इत्यत्र प्रवक्ता पदम् अलङ्कुर्वाणः सन्ति। इमे महोदयाः सम्पूर्णानन्द संस्कृत विश्वविद्यालयः साहित्याचार्यं दर्शनाचार्यम् इति पदं प्राप्तवन्तः, तथा च उत्तर प्रदेश राज्यपालतः स्वर्णपदकं च लब्धवन्तः। इमे महोदयाः 10 शोधपत्राणि प्रस्तुतीकृतवन्तः। उत्तर प्रदेश संस्कृत संस्थाने च महोदयः प्रशिक्षकरूपेण अपि कार्यं कृतवन्तः। पुनश्च एतेषां महोदयानाम् अस्मिन् कार्यक्रमे मम पक्षतः, उत्तर प्रदेश संस्कृत संस्थान पक्षतः हार्दं स्वागतम्, अभिनन्दनं च। अस्मिन्नेव स्वागतक्रमे उत्तर प्रदेश संस्कृत संस्थानस्य निदेशकवर्यः श्री विनय श्रीवास्तव महोदयानां, प्रशासनाधिकारी जितेन्द्र महोदयानां, प्रशिक्षण प्रमुखः श्री सुधीष्ट मिश्र महोदयानां, पर्यवेक्षकः श्री भगवान सिंह चौहान महोदयानां,
प्रशिक्षण समन्वयक श्री धीरज मैठाणी महोदयानां, श्री दिव्यरंजन महोदयानां, सुश्री राधा महोदयानां च हार्दं स्वागतम् अभिनन्दनं च। तथा च अस्मिन् कार्यक्रमे उपस्थितानां भवतां सर्वेषां मम पक्षतः उत्तर प्रदेश संस्कृत संस्थान पक्षतश्च हार्दं स्वागतम् अभिनन्दनं च। धन्यवादः। धन्यवादः भगिनी। हरि ओम महोदय, अंशु महोदय म्यूट् अस्ति। क्षम्योऽस्मि अहं। धन्यवादः भगिनी। यत् सर्वेषां स्वागतं कृतवती, अभिनन्दनं च कृतवती, तस्याः स्वागतम् अभिनन्दनं च अहं करोमि। मम पक्षतः भवत्याः स्वागतम् अभिनन्दनं च। अस्मिन्नेव क्रमे अत्र यथा सांस्कृतिककार्यक्रमाः आयोज्यन्ते तथैव संस्कृतकार्यक्रमे अपि सांस्कृतिककार्यक्रमाः भवन्ति। अस्मिन्नेव क्रमे अत्र संस्कृतगीताय अहम् अत्र उपस्थिता सोनम गोस्वामी भगिनी निवेदयामि। सोनम गोस्वामी भगिनी, संस्कृतगीतम्। नमो नमः सर्वेभ्यः। मा कुरु दर्पं मा कुरु गर्वं मा भवमानी मानय सर्वं मा कुरु दर्पं मा कुरु गर्वं मा भवमानी मानय सर्वं मा भज दैन्यं मा भज शोकं मुदितमना भव मोदय लोकं मा भज दैन्यं मा भज शोकं मुदितमना भव मोदय लोकं मा कुरु दर्पं मा कुरु गर्वं मा भवमानी मानय सर्वं मा वद मिथ्या मा वद व्यर्थं न चल कुमार्गे न कुरु अनर्थं मा वद मिथ्या मा वद व्यर्थं न चल कुमार्गे न कुरु अनर्थं पाहि विपन्नं पालय दीनं लालय जननी जनकविहीनं मा कुरु दर्पं मा कुरु गर्वं मा भवमानी मानय सर्वं मानय सर्वं तनयं पाठय तनयां पाठय शिक्षकनीतिं दोषमवारय तनयं पाठय तनयां पाठय शिक्षकनीतिं दोषमवारय कुरु उपकारं कृत्यमुदारम् अपनय दूरे चित्तविकारं कुरु उपकारं कृत्यमुदारम् अपनय दूरे चित्तविकारं मा कुरु दर्पं मा कुरु गर्वं मा भवमानी मानय सर्वं
पिब किञ्चिद् वस्तु निषीधम् मा भज दुर्व्यसनं परिहेयम् मा पिब किञ्चिद् वस्तु निषीधम् मा भज दुर्व्यसनं परिहेयम् मा नय फलमपि व्यर्थ समयम् कुरु जगदीश्वर चिन्तमभयम् मा नय फलमपि व्यर्थ समयम् कुरु जगदीश्वर चिन्तन अभयम् मा कुरु दर्पं मा कुरु गर्वं मा भवमानी मा नय सर्वं मा नय सर्वं। धन्यवादः। धन्यवादः भगिनी, बहु शोभनं, बहु उत्तमम्। अस्मिन्नेव क्रमे अत्र कक्षायाः अनुभवः अपि किञ्चित् भवति एव। शिक्षकाः तु वदन्ति एव एतन्निमित्तं संस्कृतकक्षाम् आगच्छन्तु, संस्कृत पठन्तु, परन्तु यः तत्र पठति तस्य अनुभवः अवश्यमेव वयं शृणुमः। सः सम्यक्तया बोधयितुं शक्नोति यत् संस्कृतस्य कक्षायां किं भवति, कथं पाठ्यते इति। तस्मिन्नेव क्रमे अत्र अरुणकुमारमहोदयं निवेदयामि। अरुणकुमारमहोदयः स्व अनुभवं कथयति। श्रीमान् अरुणकुमारमहोदयः। सर्वेभ्यः नमो नमः। मम नाम अरुणः। अहं प्रयागराजतः अस्मि। अहं सेवानिवृत्त रेलवे अभियन्ता अस्मि। मम आयुः इदानीं 76 अस्ति। अहं संस्थान द्वारा संचालित ऑनलाइन कक्षायाः द्वितीयस्तरस्य छात्रः अस्मि। अस्याः संस्कृतकक्षायाः सूचना मया अन्तर्जालमाध्यमेन प्राप्ता। अहं संस्थानस्य आभारी अस्मि। संस्कृतेन विना मम जीवनं व्यर्थम्। संस्कृतं न केवलम् एका भाषा अस्ति, अपितु अस्माकं संस्कृतिः अस्ति। ऑनलाइन कक्षायाः वयं वर्ण, माहेश्वर सूत्र, धातु, लकार, प्रत्ययः इत्यादिषु विषयेषु पठामः। कक्षा बहु आनन्देन भवति। शिक्षिकाणां पाठनशैली अपि अत्यन्त मधुरा अस्ति। अहम् इतोपि अधिक संस्कृतस्य ज्ञानम् इच्छामि इति उक्त्वा अहं विरमामि। धन्यवादः। धन्यवाद महोदयः। भवताम् अनुभवं श्रुत्वा सर्वेपि जागरूकाः भवेयुः, संस्कृताय समयं यच्छेयुः इति एव निवेदयामि, इति एव कामयामि। अस्मिन्नेव क्रमे तत्र अस्माकं मध्ये अत्र मुख्यवक्तृरूपेण उपस्थिताः मम अग्रजाः डॉक्टर रामप्रवेश त्रिपाठी वर्याः। तस्यापि आशीर्वचनम् अभिसिञ्चनं च वयं प्राप्नुमः। तन्निमित्तं डॉक्टर रामप्रवेश त्रिपाठी वर्यं निवेदयामि यत् अस्माकं सुमुखारविन्द द्वारा अस्माकं अभिसिञ्चनं
कुर्वन्तु, अस्माभ्यम् आशीर्वादं च यच्छन्तु। श्रीमन्तः तत्र रामप्रवेश त्रिपाठीवर्यः। हरि ओम। जी श्रूयते। अस्तु। ॐ गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवामभागं नारायणप्रियमनङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। श्री विश्वनाथो विजयतेतराम। अत्र उत्तर प्रदेश संस्कृत संस्थानेन संचाल्यमानायां सरल संस्कृत संभाषण शिविर योजनायां संचालिताः इयं संस्कृत संभाषण सदस्यकक्षा। अत्र उपस्थिताः सर्वे सुपरिचिता एव प्रायः। अस्य सामूहिक संभाषण कक्षायाः संचालकाः प्रशिक्षवः सुधियः सर्वेभ्यः मम नमस्काराः। अयि बान्धवाः, वयं साम्प्रतं स्वतन्त्रे भारते जीवामः, विचरामः। स्वतन्त्र भारतं भारतस्य प्रथमः प्रधानमन्त्री पंडित जवाहरलाल नेहरू महाभागेन स्वकीयाम् आत्मकथायां लिखितं संस्कृतम् अस्माकं देशस्य निधिः। तस्याः संरक्षणस्य, तस्याः संस्कृत भाषायाः सुरक्षायाः उत्तरदायित्वं स्वतन्त्रे भारते आपतितम्। भवन्तः सर्वे जानन्तः स्युः यत् संस्कृत भाषा संविधान द्वारा, भारतीयस्य यत् संविधानं वर्तते तेन संविधानेन अङ्गीकृताः याः 22 भाषाः सन्ति, तेषु संस्कृतमपि वर्तते। संविधाने लिखितं राजभाषायाः हिन्द्याः शब्दकोशेषु यदापि नूतनशब्दानां योजनस्य आवश्यकता अनुभूयते तदा नूतनशब्दनिर्माणार्थं संस्कृताय एव प्राथमिकता देयते। तो इयं भाषा सांविधानिकी भाषा अस्ति। तो ये संविधानस्य महिमाम् अधिकं गायन्ति, तेषां कृते तेपि राजनेतारः संस्कृतं प्रति बहूनि दुर्वचनानि अपि कथयन्ति, परन्तु ते एतत् न जानन्ति यत् संविधानेन इदं परिपोषितं वर्तते। तो इयं भाषा सांविधानिकी भाषा अस्ति। इयम् अस्माकं जीवनशैली। संस्कृतं विना यदि जीवनशैलीम् अनुचरामः तर्हि अस्माकं जीवनशैली पशुवत् भवति। यतोहि एकः प्रसिद्धः श्लोकः वर्तते,
आहार निद्रा भय मैथुनं च सामान्यमेतत् पशुभिर्नराणाम् ज्ञानं हि तेषाम् अधिको विशेषो ज्ञानेन हीना पशुभिः समान। तो ज्ञानं नाम संस्कृत ज्ञानं। यदि संस्कृत ज्ञानं नास्ति, संस्कृतम् अस्माकं जीवने नास्ति, तर्हि अस्माकं जीवने पशु। अतः संस्कृतम् अस्माकं भारतीयानां जीवनशैली वर्तते। संस्कृतिः संस्कृताश्रिताः एका काचित् भणितिरस्ति। तो संस्कृतिः नाम कस्यापि भूभागस्य आचारः विचारः व्यवहारः जीवनशैलीनां समुच्चयः भवति। भारतीय संस्कृतिः परोपकाराय अनेकतायामपि एकतायै विश्वबन्धुत्वस्य भावनायै धर्म अर्थ काम मोक्ष इति चतुर्विध पुरुषार्थेभ्यः आश्रम व्यवस्थायै प्राचीन ज्ञान विज्ञान परंपरायै च विश्व विश्रुता वर्तते। एतेषां बिन्दूनां ज्ञानं यैः ग्रन्थैः भवति ते सर्वे संस्कृतेनैव लिखिताः। भवन्तः जानन्ति कदाचित्। अतः तेषां ग्रन्थानां माध्यमेन भारतीयां संस्कृतिं भारतं च विज्ञातुं संस्कृताध्ययनम् अनिवार्यम्। केनचित् युक्तं विना वेदं विना गीतां विना रामायणीं कथां विना कविं कालिदासं भारतं भारतं नहीं। अतः संस्कृतं विना भारतस्य कल्पनामेव न कर्तुं शक्यते अस्माभिः। भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा इति प्रसिद्धम् आभाणकं वर्तते। भारतस्य प्रतिष्ठा द्वे संस्कृतं संस्कृतिश्च। सा संस्कृति संस्कृताश्रिता। तो संस्कृताश्रिताया संस्कृति वर्तते, तस्य संरक्षणार्थं संस्कृतस्य संरक्षणं प्रप्रथमम् आवश्यकम्। यदि संस्कृतं संरक्षितं भवति तदा एव अस्माकं जीवनशैली अपि संरक्षितं सुव्यवस्थितं च भवति। नेहरू महाभागेन स्वात्मकथायां संस्कृतरक्षणस्य चर्चां करोति। स्वतंत्र भारते संस्कृत संरक्षणस्य दायित्वम् आपतितम्। अनेन ज्ञायते यत् ततः पूर्वं नाम परतन्त्रे भारते संस्कृतं सुरक्षितं न आसीत्। यतोहि भवन्तः जानन्ति 35-अधिक-18तमे वर्षे अंग्रेजी शासकानां का नीतिः आसीत् भारतीय शिक्षां प्रति। तेषां नीतिः आसीत् गुरुकुल पद्धतीनां विनाशः, संस्कृतस्य विनाशः, भारतीय संस्कृतेः विनाशः। अतः सर्वे आक्रान्ताः भारत विरोधिनः भारतस्य संस्कृतिं भारतस्य संस्कृतं विनष्टुं प्रयत्नं कृतवन्तः। भवन्तः जानन्ति नालन्दा विश्वविद्यालयः सम्पूर्णदेशस्य केन्द्रं शिक्षायाः केन्द्रम् आसीत्। तत् बख्तियार खिलजी इति नामकेन दुःशासकेन यवनेन तद् विनष्टम्। तेन अस्माकं देशस्य संस्कृतं संस्कृति धर्मग्रन्थाः नष्टाः। तो नेहरू महाभागेन एतत् सर्वं
तदवलोक्य तद्विलोक्य एव एतदुक्तं स्वकीयाम् आत्मकथायां यत् स्वतन्त्रे भारते संस्कृतस्य सुरक्षायाः दायित्वम् आपतितम्। अतः इदानीं भारतः स्वतन्त्रः अस्ति तु अस्माकं दायित्वं वर्तते यत् वयं संस्कृतं रक्षयामः। तस्य संरक्षणं कथं भवति? तस्य संरक्षणम् अस्माकम् अध्ययनेन, अध्यापनेन, प्रचारेण, प्रसारेण, जनान् योजनेन भवति। यथा दिव्यरञ्जन महाभागेन उक्तं यत् गुरुदक्षिणात्वेन वयं जनान् स्वकीयान् बान्धवान् अत्र संस्कृतं पठितुं योजयामः। तदेव गुरुदक्षिणा भविता। अतः तत् भवन्तः आचरिष्यन्ति इति वयम् आशासे। यतोहि संस्कृत संरक्षणेन एव भारतं विश्वगुरुत्वेन प्रतिष्ठापयितुं शक्यते। तु एतत् प्रथमम् अस्माकं दायित्वम्। संस्कृतं सर्वेषां मनसि आगच्छति। एकः आभाणकः प्रसिद्धः अस्ति, प्रयोजनम् अनुद्दिश्य न मन्दोऽपि प्रवर्तते। तो संस्कृतस्य अध्ययनेन किं प्रयोजनम् एतदपि अस्माकं मनसि आगच्छति। तो वयं यद्या पूर्वम् उक्तवन्तः यत् अस्माकं जीवनशैली सा वर्तते। अपि च पूर्वमासीत् प्राचीनकाले सा विद्याया नियुक्तये, परन्तु अधुना वैज्ञानिके युगेऽस्मिन् एतस्य किञ्चित् अर्थपरिवर्तनं जातं। तस्य इदानीं सा विद्याया नियुक्तये। नियुक्तिदृष्ट्या संस्कृतभाषायाः किं प्रयोजनम् इत्यपि वयं ज्ञास्यामः। वयं संस्कृतं पठित्वा यथा उत्तरप्रदेश संस्कृत संस्थानेन संचाल्यते भारतीय प्रशासनिक सेवायां ये गन्तुम् अर्हन्ति छात्राः, तेषां निमित्तम् एका कक्षा सञ्चालयति। तदर्थं छात्रवृत्तिः अपि प्रदास्यते। तदर्थं तु येऽपि भारतीय प्रशासनिक सेवायां गन्तुम् इच्छन्ति संस्कृत माध्यमेन तत्परीक्षां सरलतया समुत्तीर्य तत्सेवां कर्तुं शक्नुवन्ति। अथ च भारतीय सेनायां धर्मगुरु जेशियो इति उच्यते। धर्मगुरु इत्यस्यापि तत्र नियोजनं भवति। तो भारतीय सेनायामपि धर्मगुरुपदत्वेन तत्र कार्यं कर्तुं शक्यते। अपि च प्राथमिक विद्यालयात् आरभ्य विश्वविद्यालयपर्यन्तम् अध्यापनार्थं अवसरः प्राप्यते अस्माभिः। अध्यापकत्वेन, प्रवक्तृत्वेन, आचार्यत्वेन, विश्वविद्यालये प्रोफेसर् इति आचार्यत्वेन तत्र वयं सेवां प्रदातुं शक्नुमः। अथ च निधिसंस्थास्वपि सहस्राणि आवेदनानि निर्गच्छन्ति। तत्र वयं युक्तो भूत्वा तत्र कार्यं कर्तुं शक्नुमः। आकाशवाण्यां, दूरदर्शने च समाचारवाचकरूपेण, पत्रकाररूपेण, सम्पादकरूपेण च वयं कार्यं कर्तुं शक्नुमः। संग्रहालयेषु विविध प्रशासनिक सेवासु च अनुवादकरूपेणापि तत्र नियुक्तिः प्राप्तुं शक्यते। भवन्तः जानन्ति योगः अस्माकं 21
जून मासस्य 21 दिनाङ्के अन्तर्राष्ट्रीय योग दिवसः आचर्यते अस्माभिः। तो यः योगः वर्तते अष्टाङ्गयोगः तदपि संस्कृते एव अस्ति। आयुर्वेदः, ज्योतिषं, कर्मकाण्डम् एतत् सर्वं संस्कृते एव अस्ति। तत्तत्क्षेत्रेपि वयं गत्वा कार्यं च कृत्वा प्रभूतं धनं प्रत्युत सम्मानमपि तत्र लब्धुं शक्यते। अयि बान्धवाः, विज्ञानविषयकाः ग्रन्थाः अपि संस्कृते प्राप्यन्ते। यथा आर्यभट्टस्य आर्यभटीयं, वाराहमिहिरस्य बृहत्संहिता, भास्कराचार्यस्य भास्करीयं, भरद्वाजमुनेः वैमानिकशास्त्रम् इत्येतानि बहूनि शास्त्राणि संस्कृते एव प्राप्यते। आयुर्वेदक्षेत्रे सुश्रुतसंहिता, चरकसंहिता इत्यादयः एतान् ग्रन्थान् परिशील्य वयं नूतनाः सिद्धान्ताः अपि आविष्कर्तुं शक्यते। ये विज्ञानविषयकाः छात्राः सन्ति ते संस्कृतम् अधीत्य एतत् सर्वं ग्रन्थं पठितुं शक्नुवन्ति। पठित्वा च तत् नूतनान् सिद्धान्तान् समाजस्य सम्मुखं स्थापयितुम् अर्हन्ति। अतः वैज्ञानिकविवृतेः विकासाय, देशस्य वैज्ञानिकोन्नतये च संस्कृतं पठनीयम्। सङ्गणकयुगेऽस्मिन् संस्कृतं सङ्गणकाय अपि सर्वोत्तमा भाषा वर्तते। 85 शताब्दौ फोर्ब्स पत्रिकायाम् एतद्विषयकं शोधपत्रमपि प्रकाशितमासीत्। भवन्तः जानन्ति, अंतरिक्षे ये अंतरिक्ष यद्वयम् अस्माकं वैज्ञानिकाः अन्यदेशस्यापि वैज्ञानिकाः यत् कार्यं कुर्वन्ति तत्र सैटेलाइट इति द्वारा स्वकीयं सन्देशं प्रेषयन्ति, प्राप्नुवन्ति च। तो तत्र प्राप्तुम् अन्याः भाष्याः विफलाः भवन्ति। केवलं संस्कृतमेव तत् सफलं भवति। एतस्य प्रयोगः नासा इति उत्तर अमेरिकायाः संस्थानम् अस्ति, अंतरिक्ष संस्थानं, तत् कार्यं विशेषरूपेण करोति, संस्कृतस्य प्रयोगं करोति। भवन्तः जानन्ति, संस्कृत भाषायाः प्रयोगः अन्यासु भाषासु वाक्ययोजने प्रथमं कर्तुः प्रयोगः, पुनः अन्येषां कारकाणां विन्यासः, पश्चात् क्रियायाः उक्तिः भवति। कस्याञ्चित् भाषायां क्रियायाः विशेषणानां कारकाणां च पश्चात् प्रयोगः भवति। परन्तु संस्कृते, संस्कृत व्याकरणे नास्ति एतादृशाः केऽपि नियमाः। अत्र वाक्यम् इतस्ततः कर्ता कर्म क्रिया च कृत्वापि प्रयोगः कर्तुं शक्यते। यथा आसीत् पुरा दशरथो नाम राजा अयोध्यायाम्, अस्यैव वाक्यस्य विन्यासः एवमपि भवति। पुरा अयोध्यायां दशरथो नाम राजा आसीत्, अथवा अयोध्यायां दशरथो नाम राजा पुरा आसीत् इति। कस्यापि पदस्य कुत्रापि स्थानं भवेत्, न कापि क्षतिः। सन्धीनां विधानेन वाक्यस्य विन्यासे सौकर्यमपि जायते। एकस्यां पंक्तौ समासेन बहुनां शब्दानां योजना भवितुं शक्या। यथा
कविकुलगुरु कालिदासः एकस्याः क्रियायाः विभिन्नार्थद्योतनाय 10 लकाराः अस्माकं महर्षि पाणिनिना उक्तम्। पुरा यथा हरिश्चंद्रो राजा बभूव अत्र बभूव इति लिट् प्रयोगेण ज्ञायते यत् इयं घटना पुराकालिकी सहस्रवर्षात्मिका लक्षात्मिका वा स्यात्। यथा गन्तास्मि लखनऊ नगरम् इति कथनेनैव ज्ञायते स्वः गन्तास्मि इति सामान्य भविष्यत्काले लिटः प्रयोगो वर्तते। एवं भूतकालेपि अद्यतनस्य अनद्यतनस्य च भूतकालस्य कृते पृथक् पृथक् लकारस्य प्रयोगः अस्ति। अयि बान्धवाः, संस्कृते ये शब्दाः भवन्ति ते शब्दाः अर्थान् गुणाश्च आत्मनि समाहृत्य क्रोडीकृत्य निष्पत्तिः शब्दानां भवति। यथा आचार्य तो कस्मात् आचार्य आचिनोति च शास्त्रार्थान् आचार्यं स्थाप्यते यदि स्वयं आचरते यस्मात् तस्मात् आचार्य उच्यते। छात्र कथं छात्र छत्रवत् छत्रान् गुरुदोषान् आवृणोति इति छात्र। विद्यार्थी विद्याम् अर्थयते कामयते इति विद्यार्थी। पुत्रः कस्मात् पुत्रः पुण्यं नरकात् त्रायते इति पुत्रः। सूर्यः कस्मात् सूर्यः सुवति कर्मणि लोकं प्रेरयति अतः सूर्यः। खगः कस्मात् खगः खे अर्थात आकाशे गच्छति अस्मात् खगः। एवं अर्थज्ञानाय व्यवस्थान्यासु भाषासु नास्ति। केवलं संस्कृते एव अस्ति एतत् सर्वम्। अव्युत्पन्नाः शब्दाः तेषामपि निरुक्तिः अर्थानुसन्धानिकी। सर्वं नाम च धातुजम् आह इति शाक्ताय मुनिना उक्तम्। ये सर्वे शब्दाः धातुजम्। धातुभ्यः एव सर्वे शब्दाः निर्गच्छन्ति। तो इयं भाषा वैज्ञानिकी भाषा। अस्यां भाषायां ये शब्दाः सन्ति तस्य किमपि अस्ति कारणं। तस्य गुणधर्म कारणेन तत् शब्दः उच्यते। यथा अस्माभिः पूर्वं पुत्रः शिष्यः छात्रः कथं छात्रः कथं पुत्रः कथम् आचार्यः तस्य कारणमस्ति। अन्यासु भाषासु इयं व्यवस्था नास्ति। अन्ये ये भाषाभाषिणः सन्ति तान् पृच्छन्तु। आङ्ग्लभाषिकाः ये सन्ति तान् पृच्छतु। सन् तु सन् यस् ओयन् सन् यस् यूयन् सन् तस्य उच्चारणे तु भेदः भवति। एकस्य शब्दस्य कृते मातुलस्य पितृभ्यस्य पितृभ्याश्च कृते सर्वम् एक एव शब्दः। परन्तु संस्कृते एतादृशः नियमः नास्ति। संस्कृते एकशब्दस्य कृते अनेकाः एकस्य अर्थस्य कृते अनेकाः शब्दाः सन्ति। एकस्य शब्दस्य अनेकाः अर्थाः निर्गच्छन्ति। अस्माकं शास्त्रे नैषधीयचरिते शिशुपालवधे तादृशं पद्यं माघेन श्रीहर्षेण विलिखितं वर्तते। तत् पठित्वा वयम् अनुभवितुं शक्नुवन्ति।
संस्कृतं संस्कृतसम्भाषणेन स्वास्थ्यलाभाय अपि उत्तमः विकल्पः वर्तते। संस्कृतवदनेन वाक्तन्त्रीणां पूर्णविकासः भवति। स्पष्टवक्तॄणां वाक्चिकित्सायां संस्कृतस्य उपयोगः क्रियते। भवन्तः जानन्ति, कदाचित् इंग्लैंड देशस्य लंदन नगरे स्थितः अस्ति एकः विद्यालयः, जेम्स विद्यालयः। सः जेम्स विद्यालयः तु प्राथमिकस्तरादेव अनिवार्यतया संस्कृतं पाठयति। किमर्थं पाठयति? तस्य तर्कः अपि वर्तते। तेषाम् अनुभवः अस्ति यत् संस्कृतसम्भाषणेन सर्वेषां वाग्गवयवानां समुचित विकासः जायते। संस्कृत ध्वनीनाम् उच्चारणेन कतिचन प्राणायामाः अपि अनायासेन भवन्ति। समयः अतिक्रान्तः भवति, यतोहि सन्देशोऽपि मया प्राप्तः, समापनीयम्। अस्तु, तु अहं बहु किमपि न वदिष्यामि। भवन्तः जानन्ति यत् संस्कृतम् अस्माकं निधिः अस्ति। यथा अस्माकं स्वतन्त्रभारतस्य प्रथमप्रधानमन्त्रिणा अपि उक्तं यत् संस्कृतम् अस्माकं भारतस्य निधिः अस्ति। तस्याः सुरक्षायाः दायित्वम् अस्माकं स्कन्धे अस्ति, स्वतन्त्रभारते अस्ति। अतः तस्याः भाषायाः संरक्षणम् अस्माभिः अवश्यमेव कर्तव्यं। तस्य संरक्षणम् अस्माकम् अध्ययनेन, प्रचारप्रसारेण, जनान् योजनेन एव भवति। यतोहि संस्कृतं विना भारतस्य प्रतिष्ठा और भारतं विना अस्माकं प्रतिष्ठा न वर्धयितुं शक्यते। अतः सर्वे संस्कृतं पठन्तु, प्रचारयन्तु, प्रसारयन्तु च इति उक्त्वा बहु किमपि संस्कृतविषये बहु किमपि वक्तुं शक्यते। किम् अधिकं ब्रूमः, यत् आदिनं संस्कृतस्य चर्चां कुर्मश्चेत् वयं मिलित्वा तत् समापयितुं न शक्यते। अस्य बहु वैशिष्ट्यमस्ति, परन्तु अधिकं न उक्त्वा समयस्य मर्यादा काचित् भवति, तत् मर्यादाम् अनुपालयन् अहम् इत्येव उक्त्वा अत्रैव विरमामि। जयतु संस्कृतं, जयतु भारतम्। अथ च अस्मान् आहूतवन्तः ये संस्कृत प्रशिक्षकाः सन्ति, तान् सर्वान् अहं धन्यवादान् अपि विज्ञापयामि। सर्वेभ्यः धन्यवादाः, पुनश्च नमस्काराः, सर्वेभ्यः नमो नमः। धन्यवादः अदिति महोदयाय। भवन्तः अस्मान् समयं दत्तवन्तः, अस्मान् अभिसिञ्चितवन्तः, अस्माकं मार्गदर्शनं च कृतवन्तः। पुनश्च कार्यक्रमः भवति, जनाः आगच्छन्ति, शिक्षकाः कार्यं कुर्वन्ति, तो धन्यवादः अपि तेषाम् आवश्यकमेव भवति। कारणं धन्यवादः तत्र औपचारिकरूपेण यदि धन्यवादं कुर्मश्चेत् साहसं मिलति, पुनश्च तत्र मानसिकबलमपि वर्धते। तेन कारणेनैव अस्मिन् क्रमे अस्माभिः सह प्रशिक्षिका अत्र अस्ति, अनीता पाण्डे भगिनी। अहं निवेदयामि यत् आगत्य धन्यवादज्ञापनं कुर्यात्। नमो नमः महोदय, धन्यवादः। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सर्वेभ्यो नमो नमः। उत्तर प्रदेश संस्कृत संस्थान ऑनलाइन प्रशिक्षण पाठ
निर्माययोजनाय अन्तर्गते सञ्चालितानां प्रथम द्वितीय स्तरे संस्कृतभाषाशिक्षण कक्षाणां माध्यमे प्रेरणासत्रे समाचर्यते। आयोजिते कार्यक्रमे अस्मिन् भवतां सर्वेषाम् अपि हार्दं स्वागतम् अभिनन्दनं च। अस्माकं सौभाग्यं यत् संस्कृतस्य परम विद्वांसः अस्मत् मध्ये समागताः सन्ति। तावत् अहं समावर्तेभ्यः जनता इंटर कॉलेज देवरिया संस्कृतप्रवक्तृभ्यः विद्वान्मान्येभ्यः उत्तर प्रदेश संस्कृत शिक्षा परिषदः सदस्येभ्यः कार्यक्रमस्य अस्य मुख्य प्रवक्तृभ्यः वर्य श्रीमान्य रामपरवेश त्रिपाठी महाभागेभ्यः प्रति हार्दं धन्यवादं व्यज्ञापयामि। सतस्य प्रेरणादायकेभ्यः अस्मन् संरक्षकेभ्यः मान्य निर्देशकेभ्यः विनय श्रीवास्तव महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। संस्थानेन सञ्चालितायाः समग्र सम्भाषणं योजनायाः या पर्यवेक्षकं करोति तस्मै योजना सर्वेक्षकाय भगवान् सिंह चौहान वर्याः हार्दं धन्यवादं विज्ञापयामि। समग्रे प्रशिक्षणम् एतां नेतृत्वे सम्पाद्यते तादृश प्रशिक्षण प्रमुखेभ्यः सुदिष्ट कुमार मिश्र महाभागेभ्यः हार्दं धन्यवादं विज्ञापयामि। योजना समन्वयके कक्षा प्रबन्धे प्रशिक्षकः प्रबन्धे च निरन्तरं नृत्येभ्यः प्रशिक्षणं समन्वयकेभ्यः श्री धीरज मेठारी महोदयः, दिव्यरंजन महोदयः, सुश्री राधा शर्मा महोदयायाः इति एतेभ्यः हार्दं धन्यवादं विज्ञापयामि। सत्रस्य सञ्चालने अंशु महोदयः कृतव्यः इति एतेभ्यः हार्दं धन्यवादं विज्ञापयामि। कार्यक्रमे मङ्गलाचरणं, गीतिका, प्रतिभा प्रदर्शनम् इति एतेषु भागं ग्रहणं ये कृतवन्तः तेभ्यः शिक्षार्थिभ्यः अनेनभ्यः उपस्थितेभ्यः योजनायाः अस्याः प्राणभूतेभ्यः शिक्षार्थिभ्यः अन्य सामाजिकेभ्यः च हार्दं धन्यवादं विज्ञापयामि। संस्थानिका प्रशिक्षकाः डॉक्टर श्वेता वनमाल महोदयायाः, श्री गोपालकृष्ण महोदयायाः, महेंद्र मिश्र महोदयायाः च प्रति हार्दं धन्यवाद विज्ञापयामि। पुनः एकवारं सर्वेभ्यः सादरं धन्यवादाः। नमो नमः। नमो नमः। धन्यवादः। या सर्वेषां धन्यवादं ज्ञापनं कृतवती तस्याः धन्यवादम् अहं करोमि स्वपक्षतः प्रशिक्षकाणां पक्षतश्च। अस्मिन् क्रमे कार्यक्रमस्य सम्पूर्तेः अत्र अस्माकम् अग्रजाः अत्र गोपालकृष्णमिश्रमहाभागाः उपस्थिताः सन्ति। अहं महोदयं निवेदयामि शान्तिमन्त्रं कृत्वा कार्यक्रमस्य सम्पूर्तिं कुर्वन्तु गोपालमिश्र महाभागाः। धन्यवादः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः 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 सुशान्तिर्भवतु।